अथाष्टादशः सर्गः। निर्वृत्ते तु क्रतौ तस्मिन् हयमेधे महात्मनः प्रतिगृह्यामराभागान् प्रतिजग्मुर्यथागतम् समाप्तदीक्षा नियमः पत्नीगणसमन्वितः प्रविवेशपुरीम् राजा सभृत्य बलवाहनः यथार्हम् पूजितास्तेन राज्ञा च पृथिवीश्वराः मुदिताः प्रययुर्देशान् प्रणम्य मुनिपुङ्गवम् श्रीमताम् गच्छताम् तेषाम् स्वगृहाणि पुरात्ततः बलानि राज्ञाम् शुभ्राणि प्रहृष्टानि चकाशिरे गतेषु पृथिवीशेषु राजा दशरथः पुनः प्रविवेशपुरीम् श्रीमान् पुरस्कृत्य द्विजोत्तमान् शान्तया प्रययौ सार्धमृष्यशृङ्गः सुपूजितः अन्वीयमानो राज्ञा च सानुयात्रेण धीमता एवम् विसृज्यतान् सर्वान् राजा सम्पूर्णमानसः उवास सुखितस्तत्र पुत्रोत्पत्तिम् विचिन्तयन् ततो यज्ञे समाप्ते तु ऋतूनाम् षट्समत्ययुः ततश्च 12 मासे चैत्रे नावमिके तिथौ नक्षत्रेदिति दैवत्ये स्वोच्च संस्थेषु 5 ग्रहेषु कर्कटे लग्ने वाक्पताविन्दुना सह प्रोद्यमाने जगन्नाथम् सर्वलोकनमस्कृतम् कौसल्या जनयद्रामम् दिव्यलक्षणसंयुतम् विष्णोरर्धम् महाभागम् पुत्रमैक्ष्वाकुनन्दनम् लोहिताक्षम् महाबाहुम् रक्तोष्ठम् दुन्दुभिस्वनम् कौसल्या शुशुभे तेन पुत्रेणामित तेजसा यथा वरेण देवानामदितिर्वज्रपाणिना भरतो नाम कैकेय्याम् जज्ञे सत्यपराक्रमः साक्षाद्विष्णोश्चतुर्भागः सर्वैः समुदितो गुणैः अथ लक्ष्मणशत्रुघ्नौ सुमित्रा जनयत्सुतौ वीरौ सर्वास्त्रकुशलौ विष्णोरर्धसमन्वितौ पुष्ये जातस्तु भरतो मीनलग्ने प्रसन्नधीः सार्पे जातौ तु सौमित्री कुलीरेऽभ्युदिते रवौ राज्ञः पुत्रा महात्मानश्चत्वारो जज्ञिरे पृथक् गुणवन्तोऽनुरूपाश्च रुच्या प्रोष्ठपदोपमाः जगुः कलम् च गन्धर्वा नृतुश्चाप्सरो गणाः देवदुन्दुभयो नेदुः पुष्पवृष्टिश्च खात्पतत् उत्सवश्च महानासीदयोध्यायाम् जनाकुलः रथ्याश्च जनसम्बाधा नटनर्तनसङ्कुलाः गायनैश्च विराविण्यो वादनैश्च तथा परैः विरजुर्विपुलास्तत्र सर्वरत्नसमन्विताः प्रदेयांश्च ददौ राजा सूतमागधवन्दिनाम् ब्राह्मणेभ्यो ददौ वित्तम् गोधनानि सहस्रशः अतीत्यैकादशाहम् तु नाम कर्म तथा करोत् ज्येष्ठम् रामम् महात्मानम् भरतम् कैकयीसुतम् सौमित्रिम् लक्ष्मणमिति शत्रुघ्नमपरम् तथा वसिष्ठः परमप्रीतो नामानि कुरुते तदा ब्राह्मणान् भोजयामास पौरजानपदानपि अददद्ब्राह्मणानाम् च रत्नौघममलम् बहु तेषाम् जन्मक्रियादीनि सर्वकर्माण्यकारयत् तेषाम् केतुरिव ज्येष्ठो रामो रतिकरः पितुः बभूव भूयो भूतानाम् स्वयम् भूरिव सम्मतः सर्वे वेदविदः शूराः सर्वे लोकहिते रताः सर्वे ज्ञानोपसम्पन्नाः सर्वे समुदिता गुणैः तेषामपि महातेजा रामः सत्यपराक्रमः इष्टः सर्वस्य लोकस्य शशाङ्क इव निर्मलः गजस्कन्धेष्वपृष्ठे च रथचर्यासु सम्मतः धनुर्वेदे च निरतः पितुः शुश्रूषणे रतः बाल्यात् प्रभृति सुस्निग्धो लक्ष्मणो लक्ष्मीवर्धनः रामस्य लोकरामस्य भ्रातुर्ज्येष्ठस्य नित्यशः सर्वप्रियकरस्तस्य रामस्यापि शरीरतः लक्ष्मणो लक्ष्मीसम्पन्नो बहिः प्राण इवापरः न च तेन विना निद्राम् लभते पुरुषोत्तमः मृष्टमन्नमुपानीतमश्नाति न हितम् विना
यदा हि हयमारूढो मृगयाम् याति राघवः अथैनम् पृष्ठतोऽभ्येति सधनुः परिपालयन् भरतस्यापि शत्रुघ्नो लक्ष्मणावरजो हि सः प्राणैः प्रियतरो नित्यम् तस्य चासीत् तथा प्रियः स चतुर्भिर्महाभागैः पुत्रैर्दशरथः प्रियैः बभूव परमप्रीतो देवैरिव पितामहः ते यदा ज्ञानसम्पन्नाः सर्वे समुदिता गुणैः ह्रीमन्तः कीर्तिमन्तश्च सर्वज्ञा दीर्घदर्शिनः तेषामेवम् प्रभावाणाम् सर्वेषाम् दीप्ततेजसा पिता दशरथो हृष्टो ब्रह्मा लोकाधिपो यथा ते चापि मनुजव्याघ्रा वैदिकाध्ययने रताः पितुशुश्रूषणरता धनुर्वेदे च निष्ठिताः अथ राजा दशरथस्तेषाम् दारक्रियाम् प्रति चिन्तयामास धर्मात्मा सोपाध्यायः स बान्धवः तस्य चिन्तयमानस्य मन्त्रिमध्ये महात्मनः अभ्यागच्छन्महातेजा विश्वामित्रो महामुनिः स राज्ञो दर्शनाकाङ्क्षी द्वाराध्यक्षानुवाचः शीघ्रमाख्यातमाम् प्राप्तम् कौशिकम् गाधिनः सुतम् तच्छ्रुत्वा वचनम् तस्य राज्ञो वेश्म प्रदुद्रुवुः सम्भ्रान्तमनसः सर्वे तेन वाक्येन चोदिताः ते गत्वा राजभवनम् विश्वामित्रमृषिम् तदा प्राप्तमावेदयामास नृपायेक्ष्वाकवे तदा तेषाम् तद्वचनम् श्रुत्वा सपुरोधाः समाहितः प्रत्युज्जगाम संहृष्टो ब्रह्माणमिव वासवः स दृष्ट्वा ज्वलितम् दीप्त्या तापसम् संशितव्रतम् प्रहृष्टवदनो राजा ततोऽर्घ्यमुपहारयत् स राज्ञः प्रतिगृह्यार्घ्यम् शास्त्रदृष्टेन कर्मणा कुशलम् चाव्ययम् चैव पर्यपृच्छन्नराधिपम् पुरे कोशे जनपदे बान्धवेषु सुहृत्सु च कुशलम् कौशिको राज्ञः पर्यपृच्छत्सु धार्मिकः अपि ते सन्नताः सर्वे सामन्तरिपवोजिताः दैवम् च मानुषम् चैव कर्म ते साध्वनुष्ठितम् वसिष्ठम् च समागम्य कुशलम् मुनिपुङ्गवः ऋषींश्च तान् यथा न्यायम् महाभाग उवाचः ते सर्वे हृष्टमनसस्तस्य राज्ञो निवेशनम् विविशुः पूजितास्तेन निषेधुश्च यथार्हतः अथ हृष्टमना राजा विश्वामित्रम् महामुनिम् उवाच परमोदारो हृष्टस्तमभिपूजयन् यथामृतस्य सम्प्राप्तिर्यथा वर्षमनूदके यथा सदृशदारेषु पुत्रजन्मा प्रजस्य वै प्रणष्टस्य यथा लाभो यथा हर्षो महोदये तथैवागमनम् मन्ये स्वागतम् ते महामुने कञ्च ते परमम् कामम् करोमि किमु हर्षितः पात्रभूतोऽसि मे ब्रह्मन् दिष्ट्या प्राप्तोऽसि मानद अद्य मे सफलम् जन्म जीवितम् च सुजीवितम् यस्माद्विप्रेन्द्रमद्राक्षम् सुप्रभातानिशा मम पूर्वम् राजर्षिशब्देन तपसा द्योतितप्रभः ब्रह्मर्षित्वमनुप्राप्तः पूज्योऽसि बहुधा मया तदद्भुतमभूद्विप्रपवित्रम् परमम् मम शुभक्षेत्रगतश्चाहम् तव सन्दर्शनात् प्रभो ब्रूहि यत्प्रार्थितम् तुभ्यम् कार्यमागमनम् प्रति इच्छाम्यनुगृहीतोऽहम् त्वदर्थम् परिवृद्धये कार्यस्य न विमर्शम् च गन्तुमर्हसि सुव्रता कर्ता चाहमशेषेण दैवतम् हि भवान् मम चायमनुप्राप्तो महानभ्युदयो द्विज तवागमनजः कृत्स्नो धर्मश्चानुत्तमो द्विज इति हृदयसुखम् निशम्य वाक्यम् श्रुतिसुखमात्मवता विनीतमुक्तम् प्रथितगुणयशा गुणैर्विशिष्टः परमर्षिः परमम् जगामहर्षम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 18 सर्गः।